भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीय संस्कृत संस्थानस्य वेदव्यास परिसरे व्याकरण विभागे अध्यापकः अस्मि। पाठे अस्मिन् द्वित्वे कर्तव्ये रेपस्य कारित्वाभावः इत्यमुं विषयमधिकृत्य हलोयमामि लोपः वान्तोयि प्रत्यये झरोझरि सवर्णे इत्येतान् विषयान् अधिकृत्य यथामति प्रस्तोतुं वाञ्छामि। धातृ अंशः इत्यत्र इको यनचीति सूत्रेण ऋकारस्य रेफादेशे मूर्ध स्थानसाम्यमादाय ऋकारस्य रेफादेश क्रियते। धात्रंशः इति रूपं सिद्ध्यति। धात्रंशः इति रूपे सिद्धे अचः परस्य यरः द्वे वा स्तः न त्वचि इत्यर्थकेन अनचिच इति सूत्रेण अचः परस्य यरः तकारस्य द्वित्वं भवति। धात् त्रंशः इति जाते यनोमयो द्वे वाच्ये इति वार्तिकेन मयः इति पंचमी यनः इति षष्ठी इति पक्षम् अवलम्ब्य मयः तकारात् परस्य यनः रेफस्य द्वित्वम् आपाद्यते। अत्र रेफस्य द्वित्वं प्राप्नोति, परन्तु अत्र रेफस्य द्वित्वं नैव भवति। तत्र कारणं किमिति अग्रे निरूप्यते। नेक्स्ट, द्वित्वविधानम् अष्टाध्याय्यां त्रिः कृतं वर्तते पाणिनिना। षष्ठाध्याये अष्टमाध्याये च षाष्ठं द्वित्वं धातोः भवति। अष्टमं द्वित्वं पदद्वित्वं वर्णद्वित्वं च अष्टमाध्याये द्विः द्वित्वं विहितं। तत्र एकं पदद्वित्वम् अपरं वर्णद्वित्वं च। सर्वस्य द्वे इति सूत्रेण विधीयमानं द्वित्वं पदस्य भवति। अतः तस्मिन् अधिकारे विधीयमानानि द्वित्वानि पदद्वित्वानि भवन्ति। अचोरहाभ्यां द्वे इति सूत्रेण विधीयमानं द्वित्वं वर्णस्य भवति। वर्णद्वित्व विधायक प्रकरणे द्वे सूत्रे स्तः। एकं सूत्रमस्ति अचोरहाभ्यां द्वे इति, अपरं सूत्रं वर्तते अनचिच इति। तदुत्तरम् अनचिच इति सूत्रोत्तरं द्वित्वनिषेधकानि सूत्राणि तत्र पठितानि वर्तन्ते। अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वित्वं विकल्पेन विधीयते अचोरहाभ्यां द्वे इति सूत्रेण। अचः परस्य यरः द्वित्वं भवति, अचिपरे तु द्वित्वं न भवति इति अनचिच इति सूत्रस्य अर्थः भवति। अचोरहाभ्यां द्वे इत्यस्मिन् सूत्रे अचोरहाभ्यां द्वे इति सूत्रस्य हर्यनुभवः न ह्यस्ति इत्यादीनि उदाहरणानि। अनचिच इति सूत्रस्य शुद्ध्युपास्यः रामातत् इत्यादीनि उदाहरणानि। मद्रहृदः भद्रहृदः इत्यत्र रेपस्थ्य द्वित्व प्राप्ति वारणम्। मद्रहृदः भद्रहृदः इति लक्ष्यं वर्तते। तत्र अचोरहाभ्यां द्वे इति सूत्रेण हकारोत्तरवर्तिनः रेपस्य अचोरहाभ्यां द्वे इति सूत्रेण द्वित्वं प्रवर्तते, परन्तु न भवति। रेफस्य द्वित्वं प्रति निमित्तत्वं च प्राप्तं, कारित्वं च अर्थात् उद्देश्यत्वं च प्राप्तं। द्वित्वं प्रति रेफः उद्देश्यभूतश्च तथा निमित्तभूतश्च। अतः रेफस्य यर् प्रत्याहारे प्रवेशात् उभाभ्यामपि सूत्राभ्यां यरः द्वित्वविधानात् रेपस्य कारित्वं लब्धम्। अचः पराभ्यां रेफहकाराभ्यां परस्य यरः द्वित्वविधानात् अचोरहाभ्यां द्वे इति सूत्रेण रेफस्य निमित्तत्वं च लब्धम्। हर्यनुभवः इत्यत्र अचोरहाभ्यां द्वे इति सूत्रेण यकारस्य द्वित्वं भवति। अत्रैव अचः परत्र रेफस्य सत्वात् यरः रेफस्य सत्वात् अनचिच इति सूत्रेण रेफस्य च द्वित्वं प्रवृत्तं प्राप्तं च। यत्र यत्र अचोरहाभ्यां द्वे इति सूत्रेण अच् पूर्वक रेफात् परस्य यरः द्वित्वं प्रवर्तते, तत्र तत्र अचः परस्य रेफस्य अनचिच इति सूत्रेण द्वित्वं प्रवर्तते, यतः यर् प्रत्याहारे रेफस्य च अन्तर्भावात्। यदि वयं रेफं कारिणं मत्वा रेफस्य द्वित्वं कुर्मः तर्हि तद्गत निमित्तत्वं निरवकाशं भवति। अतः निरवकाशेन तेन रेफगत निमित्तत्वेन तद्गत रेफगत कारित्वस्य बाधेपि अन्येषु यर्वर्णेषु कारित्वस्य सत्वात् न यरः कारित्वेन निरवकाशत्वम्। रहाभ्याम इति विशेष शब्देन
निमित्तत्व बोधनमेव निमित्तत्वेन कारित्वस्य बाधे बीजम्। अतः रेपस्य द्वित्वं नैव प्रवर्तते। तदुक्तं ग्रन्थकृता धात्रंशः इति। तत्र रेपस्य द्वित्वं न द्वित्वप्रकरणे रहाभ्यामिति साक्षात् श्रुतेन निमित्तभावेन रेपस्य कारित्वबाधात् इति। शब्दरत्ने चोक्तम् इत्थम्। तथा च भाष्यं रेफस्य अनुनासिक परसवर्ण द्विर्वचन प्रतिषेधो वक्तव्यः। स्वर्नयति कुंडम कुंडम रथेन मद्रहृदः भद्रहृदः न वक्तव्यः। रेफोष्मणां सवर्णाः न सन्ति नेमौ रहौ कारिणौ किं तर्हि निमित्तं द्विर्वचनस्येति इत्युक्तम्। अत्र द्वित्वप्रकरणे एव रेफस्य कारित्वं बाध्यते। संपूर्णे द्वित्वप्रकरणे रेपस्य कारित्वं नास्ति। यद् एवं च अचोरहाभ्यां द्वे अनचि च इति उभाभ्यामपि द्वित्वविधायक सूत्राभ्यां प्राप्तस्य द्वित्वस्य कारित्वं रेफे निमित्तभावेन बाध्यते। न केवलम् अचोरहाभ्यां द्वे इति सूत्रेण प्राप्त द्वित्वे एव रेफस्य कारित्वं निमित्तत्वेन बाधः, अपि तु द्वित्वप्रकरणे एव इति बोध्यम्। यतः अचोरहाभ्यां द्वे इत्यस्मिन् सूत्रे एव रेपस्य निमित्तत्वेन उपादानात् तत्सूत्र प्राप्त द्वित्वस्थले एव कारित्वस्य बाधः इति न मन्तव्यम् इत्यभिप्रायः। अन्यथा अचोरहाभ्यां द्वे इति सूत्रे प्राप्त द्वित्व विषये एव अस्य कारित्व बाधांगीकारे रेफस्य अनुनासिक परसवर्ण द्विर्वचन प्रतिषेधो वक्तव्यः इति वचनस्य द्वित्वमात्रस्य निषेध बोधनेन आरंभ प्रत्याख्यानयो फलभेदात् प्रत्याख्यान असंगति स्यात्। तदेवोक्तं शब्दरत्ने अन्यथा वचनारंभे द्विर्वचन मात्रस्य निषेधेन फलभेदे प्रत्याख्यान अनापत्तेः। यत्र यत्र द्वित्वनिमित्तत्वं तत्र सर्वत्र वाक्यांतरेण अनचि च इति सूत्रेण इत्यनेन कारित्व प्रसक्तेः अनवकाशेन तेन भाष्य प्रामाण्या सामान्यतैव द्वित्वकारित्वं बाध्यते इति भावः इत्युक्तम्। एवं अत्र रेफे निमित्तत्वेन कारित्वस्य बाधदर्शनात् तथा अन्यत्रापि बाधमाशंकते। इकोयनचीति सूत्रेण अचं निमित्तीकृत्य इकमुद्दिश्य यनादेशः विधीयते। इग्वर्णानाम् उद्देश्यत्वं निमित्तत्वं च प्राप्तम्। इग्गतोद्देश्यत्वेन तद्गत निमित्तत्वं बाध्यताम् इति अत्र आशयः। तन्न अच् प्रत्याहारे ईवुरुलु एते वर्णाश्च प्रविष्टाः। इक् प्रत्याहारे च ईवुरुलु एते वर्णाः प्रविष्टाः। इग्वर्णानाम् उद्देश्यत्वं भवतु अवशिष्टानाम् अच् प्रत्याहारान्तर्भूतानां येवो अय्यौ इत्यादीनां वर्णानां निमित्तत्वमस्तु इत्याक्षेपः। अच्त्वेन इक् प्रत्याहारान्तर्भूतानां ईवुरुलु इत्येतेषां वर्णानां निमित्तत्वस्य बाधः न संभवति। तस्मादित्युत्तरस्य इति निर्देशेन इकः निमित्तत्वं न बाध्यते। तत्र इति उत्तरस्य इत्यत्र संहितया इत्युत्तरस्य इति निर्देशः कृतः वर्तते पाणिनिना। तत्र उकारम् अचं निमित्तीकृत्य इकारस्य यनादेशः कृतः। यदि इग्वर्णानाम् उद्देश्यत्वेन निमित्तत्वस्य बाधः स्यात् तर्हि उकारस्य यनादेश निमित्तत्वं न संपद्यते इति अत्र यनादेश सहित निर्देशः अनुपपन्नो भवति। एवं च अस्मात् निर्देशात् ज्ञापकात् इकः निमित्तत्वस्य बाधो न भवति इति कैयटः अभिप्रैति। तदुक्तं मनोरमायां शुद्ध्युपास्यः इत्यादौ तु स्थानित्वेन निमित्तत्वम् इकः तस्मादित्युत्तरस्य इति निर्देशात् ज्ञापकात् बाध्यते। तदुक्तं मनोरमायां शुद्ध्युपास्यः इत्यादौ स्थानित्वेन निमित्तत्वम् इकः तस्मादित्युत्तरस्य इत्यादि निर्देशात् ज्ञापकात् न बाध्यते इति कैयटः इति। अत्र शब्दरत्नकारस्य आशयस्तु तस्मादित्युत्तरस्य इत्यादि निर्देशेन इकः निमित्तत्व बाधकल्पनम् अनावश्यकम्। यतः रेपस्य निमित्तत्वं यथा निरवकाशं तथा इकः उद्देश्यत्वं न निरवकाशम्। अवर्णे परे दधि अत्र मधु अत्र धातृ अंशः इत्यादौ इकः उद्देश्यत्वं प्राप्तमेव। तत्र इकः निमित्तत्वं नास्ति। इक् प्रत्याहारानन्तर्भूतः यः
अज्वर्णः अकारः तस्य निमित्तत्वं वर्तते। एवं च तत्र इकः उद्देश्यत्वं वर्तते। निमित्तत्वेन इकः उपस्थित्यभावभूते लक्ष्ये इकः उद्देश्यत्वेन उपस्थित्या उद्देश्यत्वेन इग्गत निमित्तस्य बाधो न भवति। अतः रेफस्य यथा एननाप्राप्तिन्यायेन उद्देश्यत्वबाधः तथा अत्र वयं नावलोकयामः काञ्चन स्थितिम्। अतः एननाप्राप्तिन्यायस्य संचार एव अत्र दुर्लभः। पुनरत्र आक्षेपः उद्गतो भवति एननाप्राप्तिन्यायेन मास्तु इकः निमित्तत्वबाधः तक्रकौण्डिन्यन्यायेन इकः निमित्तत्वस्य बाधः अस्तु इत्याशङ्क्यते। ब्राह्मणेभ्यो ददिदीयताम् इत्येकं वाक्यं, तदुत्तरं तक्रं कौण्डिन्याय इत्यपरं वाक्यं। प्रथमवाक्येन ब्राह्मणेभ्यो ददिदानं प्राप्तं, तद्ददिदानं बाधित्वा द्वितीयेन वाक्येन कौण्डिन्यगोत्रेभ्यः तक्रदानं प्राप्तम्। अत्र कौण्डिन्याय तक्रदानोत्तरं वा पूर्वं वा ददिदानस्य संभावना वर्तते एव। एवञ्च तस्मै कौण्डिन्याय ददिदानस्य अवकाशे सत्यपि तक्रदानेन ददिदानस्य बाधः दृश्यते। एवञ्च उत्सर्गविधेः अवकाशे सत्यपि अपवादेन तस्य बाधो भवति। तादृश उत्सर्ग विषयक अवकाश स्थले तक्रकौण्डिन्यन्यायमादाय उत्सर्गस्य बाधः कल्प्यते एव। अतः तेन न्यायेन अवर्णे परे इकः उद्देश्यत्वस्य सत्यपि अवकाशे तेन इग्गतोद्देश्यत्वेन तद्गत निमित्तत्वस्य बाधः अस्तु इति पूर्वपक्षी आक्षिपति। अत्र शब्दरत्नकृत इत्थं समादधाति तक्रकौण्डिन्यन्यायोऽपि अनवकाश विषये एव इति। तद्दितेषु चामादे इति सूत्रे भाष्ये च अयं विषयः स्पष्टः। तद्धि क्रोष्टृशब्दात् जगत्शब्दात् अपत्यार्थे अणुप्रत्यये कृते क्रोष्टृशब्दे अचोन्निनिति इति सूत्रेण अन्त्यवृद्धिः प्राप्ता, जगत्शब्द विषये अत उपधाया इति सूत्रेण उपधावृद्धिश्च प्राप्ता। उभयत्र अन्त्यवृद्धिम् उपधावृद्धिं च प्रभाद्य आदिवृद्धिः प्रवर्तते तद्दितेषु चामादे इति सूत्रेण। ततः परं सौश्रुतः इत्यत्र शुश्रुतः अपत्यम् इत्यर्थे सुश्रुत शब्दात् अणुप्रत्यये कृते अन्त्यवृद्ध्युपदावृद्ध्योः अप्राप्ति स्थले आदिवृद्धे सावकाशत्वात् सावकाशता आदिवृद्ध्याः वर्तते। अतः सावकाशतया आदिवृद्ध्या अन्त्योपदावृद्ध्योः बाधः भवितुं नार्हति इति उपन्यस्य उभयपदवृद्धिसिद्धि प्रयोजके अनुशतिकादिगणे पुष्कर शब्दपाठः आदिवृद्धिः अन्त्योपदावृद्ध्यो बाधिका इत्यमुम् अंशं ज्ञापयति। अन्यथा पुष्कर शब्दात् ईं प्रत्यये कृते आदिवृद्ध्या उपदावृद्ध्या च पौष्करसादिः इति अभीष्टे रूपे सिद्धे पुनः उभयपदवृद्धि सिद्धये अनुशतिकादिगणे तत्पाठः व्यर्थः भविष्यति। तद्व्यर्थीभूय आदिवृद्धिः अन्त्योपदावृद्ध्योः बाधिका इत्यत्र ज्ञापकम्। एवं च तक्रकौण्डिन्यन्यायो वा एननाप्राप्तिन्यायो वा तदप्राप्योगे अनवकाशस्थले एव प्रवर्तते। तथा च एतद्भाष्य पर्यालोचनेन सावकाशत्वमात्रे सति बाधो भवति इति नार्थः। क्वचित् लब्धावकाशः सन् तदप्राप्तिस्थले यः अनवकाशः भवति तेन बाधो भवति इत्यर्थः। अनुशतिकादिगणे पुष्कर शब्द पाठेनैव आदिवृद्धे अन्त्योपदावृद्धे बाधकत्वं साध्यते। अन्यथा पूर्वोक्त रूप अनवकाशत्वाभावेन आदिवृद्ध्या अन्त्योपदावृद्ध्योः बाधः न स्यात्। अतएव ज्ञापकद्वारा तस्या वृद्धेः तयोः अन्त्योपधावृद्ध्योः बाधकत्वम् उक्तम्। एवं च स्पष्टमेव एननाप्राप्तिन्यायः तक्रकौण्डिन्यन्यायमूलकः इति। अतः उभयोरपि अनवकाशत्वे एव प्रवृत्तिः। एवं च इग्गतोद्देश्यत्वस्य मधु अत्र इत्यादौ चारितार्थ्येऽपि अनवकाशत्वाभावात् न तद्गतोद्देश्यत्वेन इग्गतनिमित्तत्वस्य बाधः। नापि इमौ न्यायौ विधेयविषयकौ। विशेषविहितेन सामान्यविहितं बाध्यते इति व्यवहारेण इमौ न्यायौ विधेयविषयकौ इति नापादनीयम्। अपूर्वबोध्यत्वेन निमित्तत्वादीनामपि विधेयत्वाक्षतेः। तथा च धात्रंशः इत्यत्र रेपस्य द्वित्वे कर्तव्ये कारित्वबाधः वर्तते। तद्वत् इकोयनचि इत्यत्र इग्गत उद्देश्यत्वेन तद्गत निमित्तत्वस्य बाधो न। ततः परं धात्रंशः इत्यत्र तकारस्य द्वित्वं भवत्येव अनचि च इति सूत्रेण विकल्पेन। अतः तत्र रूपद्वयं सिद्ध्यति, धात् त्रंशः धात्रंशः इति।
लाकृतिः ल आकृतिः इत्यत्र तु एकमेव रूपं तत्र यरः लकारस्य अचः परत्वाभावात् न अणचि च इति सूत्रेण द्वित्व प्रसक्तिः मयः परत्वाभावाच्च न यणोमयोद्वेवाच्ये इति वार्तिकेन च किंच लं सूत्रभाष्य प्रामाण्येन ईदृशानां लक्ष्याणाम् अनभिधानमेव इति बोध्यम् लकारस्य स्थाने दन्तोष्ठ स्थानसाम्यमादाय वकारादेशस्तु न भवति स्थानिन स्थाने तत्समानस्थानकस्य आदेशस्य अत्र सत्वात् अधिकस्थानकस्य आदेशस्य नात्र प्रवृत्तिः अतः लकारस्य स्थाने लकारादेश एव लाकृतिः इत्येव अत्र रूपं ज्ञातव्यं तथापि एतादृशानां लक्ष्याणाम् अनभिधानमेव इति बोध्यम् एतावता द्वित्वस्य आनन्त्यापत्तिरूप द्वित्वे कर्तव्ये रेपस्य कारित्वबाधः प्रोक्तः इतः परं हलोयमाममि लोपः इति सूत्रम् अधिकृत्य अत्र उच्यते हलोयमाममि लोपः इति हि सूत्रं लोपविधायकं सूत्रमिदं झयोः अन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति पदम् अनुवर्तते हलः परस्य यमः यमिपरे लोपो वा विधीयते अनेन सूत्रेण अत्र यमः यमिपरे यथासंख्यं लोपो भवति तेन माहात्म्यं तादात्म्यम् इत्यत्र तकारात् हलः परत्र मकारस्य यमः यकारे यमिपरे न लोपः यतः यमामिमि इत्यत्र यथासंख्याम् आश्रियते त यकारस्य यकारे परे एव लोपः वकारस्य वकारे परे एव लोपः रेफस्य रेपे परे एव लोपः इति यथासंख्येन प्रवृत्त्या मकारस्य मकारे परे एव लोपप्रसक्तिः तेन माहात्म्यं तादात्म्यम् इत्यादौ मकारात् यमः परत्र यकारस्य यमः सत्त्वेपि अत्र लोपो नास्ति इतः अग्रे सूत्रमस्ति झरोझरि सवर्णे इति तेन सूत्रेण हलः परस्य झरः सवर्णे झरि परे लोपः विधीयते अनेन सूत्रेण झरः लोपः हलोयमाममि लोपः इति सूत्रेण यमः लोपः विधीयते उभे सूत्रे मिलित्वा एकीकृत्य हलो यराम यरि सवर्णे लोपः इति सूत्ररचनापि कर्तुं शक्यते एवं सति किमर्थं तथा न सूत्रितम् इति प्रश्नः अत्र समुदेति यद्येवं सूत्रितं स्यात् तर्हि आध्नोतु मूर्धनः आर्तनी इत्यादौ रेपात् फरस्य तवर्गीयस्य वर्णस्य यरः लोपः स्यात् सवर्ण यर्परकत्वात् अतः हलो यराम यरि सवर्णे लोपः इति न सूत्रितम् झरोझरि सवर्णे हलो यमाममि लोपः इति पृथक् योगकरणे तु पूर्वोक्तेषु उदाहरणेषु न दोषः पूर्वोक्तेषु उदाहरणेषु तवर्गीयस्य वर्णस्य सवर्ण नकारपरकत्वेपि नकारस्य झरि अनन्तर्भावात् झरोझरि सवर्णे इति सूत्रेण न तत्र लोपस्य प्रसक्तिः न वा हलोयमाममि लोपः इति सूत्रेण लोपस्य प्रसक्तिः नकारस्य नकारे परे एव लोपस्य संभवात् अतः भिन्नसूत्ररचना एव श्रेयसी इति ज्ञातव्या ततः परं सूत्रमस्ति वान्तो हि प्रत्यये इति इदं सूत्रम् अधिकृत्य किञ्चित् प्रतिपादयामि वान्तो हि प्रत्यये इति हि सूत्रम् वान्तः इ प्रत्यये इति पदच्छेदः विशेषणमुपादाय विहितं कार्यं विशेषणान्तस्य भवति इति येन विधिस्तदन्तस्य इति सूत्रेण बोध्यते इ इति प्रत्यये इत्यस्य विशेषणं विशेषणत्वेपि नात्र येन विधिस्तदन्तस्य इति सूत्रानुसारं तदन्तविधिः येन यान्ते प्रत्यये इत्यर्थः सिद्ध्यति यतः तस्य सूत्रस्य अपवादभूता परिभाषा काचिदस्ति यस्मिन् विधिस्तदादावल्ग्रहणे इति इयं परिभाषा काचित् वाचनिकी परिभाषा यत्र विशेषणं सप्तम्यन्तं वर्णात्मकं च तत्र तदादिविधिः आश्रयणीयः इति बोधयति इयं परिभाषा एवञ्च अनया परिभाषया ई प्रत्यये इत्यस्मात् यादौ प्रत्यये परे इत्यर्थः सिद्धः अतः ई इति विशेषणं प्रत्यये इत्यस्य विशेषणं वर्णरूपं सप्तम्यन्तं च एवं च एतत् परिभाषा संचारेण ई प्रत्यये इत्यस्मात् यादौ प्रत्यये परे इत्यर्थः सिद्धः एवं च यादौ प्रत्यये परे ओदौ तोः वान्तौ आदेशौ भवतः इति सूत्रार्थः सिद्धः वान्तो ई प्रत्यये इत्यस्य ओदौ तो स्थाने वान्तौ आदेशौ भवतः इत्यर्थस्तु पूर्वसूत्रपर्यालोचनेन लभ्यते वान्तज्ञानाय पूर्वसूत्रपर्यालोचनस्य आवश्यकता च वर्तते अत्र पूर्वसूत्रे च औ आव् इति द्वौ आदेशौ वान्तौ
तयोः वान्तयोः आदेशयोः स्थानित्वेन ओदौ तौ एव निर्णीतौ इत्यतः अयमर्थः उक्तः। अतः यद्यपि वान्तो हि प्रत्यये इत्यत्र स्थानिनः निर्देशो नास्ति, वान्तज्ञानाय पूर्वसूत्रपर्यालोचनस्य आवश्यकत्वात् तद्वारा वान्तज्ञानाय पूर्वसूत्रपर्यालोचनेन वान्त आदेशयोः स्थानिनौ कौ इत्यपि निर्णीयते। अत्र अस्य सूत्रस्य उदाहरणं पश्यामः। गो शब्दात् विकारार्थे यत् प्रत्यये कृते गो य इति जाते अनेन सूत्रेण वान्तादेशे गव्यमिति रूपं सिद्धम्। गो शब्दात् युति शब्दे परे यादि प्रत्ययपरकत्वाभावात् सूत्रेण वान्तादेशे अप्राप्ते गोर्युतौ छन्दस्युपसंख्यानमिति वार्तिकेन गो शब्दस्य ओकारस्य युति शब्दे परे अवादेशे गव्यूतिः इति रूपं सम्पन्नम्। गव्यम् इत्यत्र लोपशाकल्यस्य इति सूत्रेण वकारस्य लोपः आशंकितः, परन्तु यकारादि प्रत्ययपरकत्वात् एचिभमिति सूत्रेण भसम्यायासत्वात् अवर्णपूर्वयोः पदान्तयोर्यवयोर् लोपस्याद्वा अशि इत्यर्थकेन लोपशाकल्यस्य इति सूत्रेण वलोपस्य प्राप्तिरेव नास्ति। यतोहि तत्र भसम्या वर्तते, पदसंज्ञा नास्ति, पदान्ते यकारो नास्ति इति कारणात्। अतः गव्यमित्यत्र वकारलोपस्य प्रवृत्तिर्न। गव्यूतिः इत्यस्मिन् लक्ष्ये अंतर्वर्तिनीं सुपमादाय गव् इत्यस्य पदत्वं सम्पाद्य लोपशाकल्यस्य इति सूत्रेण वकारस्य लोपः आपादितः, अथवा हलि सर्वेषाम् इति सूत्रेण विकल्पेन लोपः प्राप्तः। तद्वारणाय किं कृतं? गोर्यूतौ छन्दस्युपसंख्यानम् इत्यस्मिन् वार्तिके छकारात् पूर्वत्र वकारः कश्चन प्रश्लिष्टः, तस्य च वकारस्य लोपो भवति लोपो व्योर्वलि इति सूत्रेण। स च वकारः प्रश्लिष्टः वकारः वान्तः इत्यस्य विशेषणत्वात् तदन्तविधिः भवति। तेन पुनः वान्तः इत्ययम् अंशः उपस्थितो भवति। वान्तः भवति इति कथनेन वान्तादेशस्य न कश्चन विकारो भवति इत्य अर्थः कल्प्यते। तेन गव्यूतिः इत्यत्र वकारः परित्रातो भवति। वकारः यदि लुप्तश्चेत् वान्तादेशे विकारो भवति। अतः वान्तः इति कथनेन वान्तादेशस्य विकारः बाध्यते इति कारणात् तत्र गव्यूतिः इत्यत्र वकारस्य लोपो न वकारः परित्रातो भवति। यदि वकारस्य प्रश्लेषे प्रयोजनं स च वकारः चकारात् पूर्वत्र प्रश्लिष्टः लोपो व्योर्वलि इति सूत्रेण लुप्तः अस्ति इति ज्ञातव्यः। गव्यम् इति ओकारस्य अवादेशे उदाहरणं यादौ प्रत्यये परे। लूञ्छेदने इत्यस्मात् धातोः ओरावश्यके इति सूत्रेण अवश्य शब्दे उपपदे उकारान् धातो न्यत्प्रत्ययः भवति इत्यतः अत्रापि न्यत्प्रत्यये अनुबन्धलोपे लूया इति जाते णित्वात् वृद्धौ कृतायां लौया इति जाते वान्तोयि प्रत्यय सूत्रेण आवादेशे लाव्यमिति रूपम् औकारस्य आवादेशे उदाहरणमिति बोध्यम्। ततः परम् उरण् रपरः इति सूत्रमधिकृत्य प्रतिपाद्यते। अत्र उरण् रपरः इति सूत्रम् उहु अण् रपरः इति पदच्छेदः। उहु इति ऋषब्दस्य षष्ठ्येकवचनं। रः परः यस्मात् सः रपरः। रपरः इति अण् इत्यस्य विशेषणम्। अत्र अण् प्रत्याहारे आ इ उ इत्येते वर्णाः अन्तर्भवन्ति। अनुदित् सूत्रं विहाय अण् प्रत्याहारः सर्वत्र पूर्वेण नकारेण इति अनुदित् सूत्र पठनावसरे एव निरूपितम्। एवं च रः इति प्रत्याहारः लन् सूत्रे लकारोत्रवर्तीयः अकारः अनुनासिकः। तेन अनुनासिकेन वर्णेन सह तेन तस्य उपदेशे अनुनासिक इति सूत्रेण इत्संज्ञा भवति। तेन लन् सूत्रस्थेन इत्सम्यकेन अवर्णेन सहोच्चारितः हयवरत् सूत्रस्थः रेपः इत्थं र इति प्रत्याहारः सम्पन्नो भवति। तस्मिन् च प्रत्याहारे र ल इति इमौ वर्णौ वर्तेते। ऋलुवर्णयोर्मितस्सावर्ण्यं वाच्यम् इति वार्तिकस्य सद्भावात् अत्र सूत्रेण उहु इति शब्देन लकारस्य च ग्रहणं भवति। तथा च उरण्डपरः इति सूत्रस्य ऋकारस्य स्थाने प्रवर्तमानः अनादेशः रेफपरकः सन् प्रवर्तते। लुवर्णस्य स्थाने प्रवर्तमानः अनादेशः लकारपरकः सन् प्रवर्तते इत्यर्थः सिद्ध्यति। कृष्णऋद्धिः इत्यत्र आद्गुणः सूत्रेण पूर्वपरयोः अकारस्य ऋकारस्य च स्थाने गुणैकादेशः भवति। नष्टाश्वदग्धरथन्यायेन अकार ऋकारयोः स्थाने अकारः गुणसम्यकः आदेशः प्रवर्तते। एवं ऋवर्णस्य स्थाने
प्रवर्तमानः सः अकारादेशः उरन् रपरः इति सूत्रसहकारेण रपरः प्रवर्तते। तथा च अकार ऋकारयोः स्थाने अर् इत्ययमादेशो भवति। तेन कृष्णर्धिः इति रूपं सिद्ध्यति। तव लकारः इत्यत्र अकारस्य लकारस्य स्थाने प्रवर्तमान अकारादेशः लकारपरकः सन् प्रवर्तते। अकारस्य लकारस्य च स्थाने अल् इत्ययमादेशः प्रवर्तते। तवल्कारः इति रूपं सिद्ध्यति। कृष्णर्धिः इति जाते अचोरः अभ्यां द्वे इति सूत्रेण दकारस्य विकल्पेन द्वित्वे कृष्णर्धिः इति रूपम्। द्वित्वाभावपक्षे कृष्णर्धिः इत्यत्र झरोझरि सवर्णे इति सूत्रेण विकल्पेन दकारलोपे कृष्णर्धिः इति रूपमिति अत्र त्रीणि रूपाणि सिद्ध्यन्ति। अत्र मनोरमायां द्वित्वकथनावसरे ऋदुधातोः धकारस्य द्वित्वं भवति इत्युक्तम्। ऋदुधातोः तिन् प्रत्यये तिनः तकारस्य जशस्तथोर्धोधः इति सूत्रेण धकारादेशे झलां जश् झषि इति सूत्रेण धातोः धकारस्य जस्त्वेन दकारे ऋद्धि शब्दः निष्पन्नो भवति। एवं सति ऋदुधातोः धकारस्य द्वित्वम् इति कथं ग्रन्थकृता प्रतिपादितं? किंच पूर्वोत्तरासिद्धम् अद्वित्वे इति परिभाषा काचिदस्ति। द्वित्वभिन्ने पूर्वशास्त्रे कर्तव्ये परं शास्त्रम् असिद्धं भवति इति तदर्थः। द्वित्वे कर्तव्ये तु परशास्त्रं नासिद्धम्। अतः द्वित्वे कर्तव्ये तत्र प्रवृत्तस्य अत्र दकारस्य द्वित्वे कर्तव्ये तत्र प्रवृत्तस्य जस्त्वस्य असिद्धत्वाभावात् ऋद्धिः इत्यत्र दकारस्यैव द्वित्वकथनम् उचितं, न तु धकारस्य इति चेत् जस्त्व प्रवृत्त्युत्तरं वा अनन्तरं वा द्वित्वे कृते रूपे विशेषः नास्ति इति कारणात् तथा प्रतिपादितमिति शब्दरत्नकारः मूलपङ्क्तेः समर्थनं करोति। झरोझरि सवर्णे इति सूत्रम्। हलोयमामिलोपः इत्यस्मात् सूत्रात् हलः लोपः इति पदद्वयमपि अनुवर्तते। झयोः अन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति पदम् अनुवर्तते। तथा च हलः परस्य झरः लोपः विकल्पेन भवति सवर्णे झरि परे इत्यर्थः सिद्धः। अस्य सूत्रस्य च कृष्णर्धिः इति दकारस्य लोपे रूपं सिद्धं भवति। प्राचीनैः अस्मिन् सूत्रे विकल्पानुवृत्तिः नोक्ता, तत्तु तेषां ग्रन्थे न्यूनता अस्त्येव। अस्मिन् सूत्रे विकल्पानुवृत्ते सत्वं कैश्चित् व्याख्यातृभिः ज्ञापकमादाय समर्थितम्। शरोचीति सूत्रमेव तत्र ज्ञापकम् इति ते आहुः। तत्र च भाष्यवचनमपि प्रमाणत्वेन प्रदर्शितवन्तः ते व्याख्यातारः। आदौ शरोचीति इदं सूत्रं विकल्पानुवृत्तौ कथं ज्ञापकम् इत्युक्त्वा तत्खण्डनं च अत्र प्रतिपाद्यते। शरोचीति हि सूत्रम् अचिपरे शरः द्वित्वं न भवति इति तदर्थः। चतुर्षु इत्युदाहरणमस्य। यदि लोपः नित्यः स्यात् तर्हि शरोचि द्वित्वनिषेधः व्यर्थो भवति। वर्णस्य द्विश्रवणवारणाय सूत्रमिदम् आरब्धम्। लोपस्य नित्यत्वे द्वित्वोत्तरं कृतद्वित्वस्य वर्णस्य लोपे वर्णस्य वारद्वयश्रवणवारण संभवे सति द्वित्वनिषेधः व्यर्थः सन् लोपस्य वैकल्पिकत्वं ज्ञापयति। लोपाभावपक्षे वर्णस्य द्वित्वश्रवणं स्यात्, अतः वर्णस्य वारद्वयश्रवणवारणाय शरोचीतीदं सूत्रं सार्थकम् इति। तत्र भाष्यवचनमपि प्रमाणत्वेन प्रतिपादितम्। अनुवर्तते विभाषा शरोचि यद्वारयत्ययं द्वित्वम् इति तन्न। शरोचि इतीदं सूत्रं विकल्पानुवृत्तौ न प्रमाणम्, यतः लोपस्य नित्यत्वे द्वित्वं लोपापवादः भवति। कृतेपि द्वित्वे लोपेन कृतद्वित्वस्य एकस्य वर्णस्य अपायात् द्वित्वकरणं निष्प्रयोजनं स्यात्, अतः द्वित्वं लोपापवादः भवति। एवं सति द्वित्ववारणाय शरोचीतीदं सूत्रं सार्थकमेव। अतः शरोचीतीदं सूत्रम् इति विकल्पानुवृत्तौ न प्रमाणम् इति ज्ञायते। तर्हि विकल्पानुवृत्तौ प्रमाणान्तरम् अनुसर्तव्यम्। तच्च अनुदित् सूत्रस्थम् अनुग्रहणमेव लोपस्य वैकल्पिकत्वे प्रमाणम्। तद्धि अनुदित् सूत्रे अन् प्रत्याहारः परेण नकारेण कृतः प्रत्याहारः। अज्वर्णानामेव सवर्णवर्णानां सत्वात् अज् भिन्नाः ये अणुवर्णाः हायावाराल इत्यादयः तेषां सवर्णवर्णानाम् अभावात् तैः वर्णैः सवर्णग्राहकत्वस्य आवश्यकताया असत्वात् असम्भवाच्च किमर्थमत्र सूत्रे अन्ग्रहणपर्यन्तम् अनुधावनम् अज्ग्रहणमेव भवतु इत्याक्षेपः। तत्र यवलवर्णानां सानुनासिक निरनुनासिक भेदेन सवर्णवर्णसत्वात् तैः यवलवर्णैः स्वसवर्णग्रहणाय अन्ग्रहणं कृतम् इत्युक्तम्।
तत्प्रयोजनं तु संयन्ता इत्यत्र सानुनासिकस्य यकारस्य अणचिच इति सूत्रेण द्वित्वे संयुञु यन्ता इति रूपसिद्धिरेव। संयन्ता इति स्थिते अनुस्वारस्य हि परसवर्णः इति सूत्रेण परसवर्णे नासिक्यस्य अनुस्वारस्य स्थाने नेक्स्ट स्थानसाम्यमादाय स्थानसाम्येन सानुनासिके यकारे कृते संयुयन्ता इति जाते अणचिच इति सूत्रेण सानुनासिकस्य यकारस्य अनुदित सूत्रबलेन यर्प्रत्याहारे अंतर्भावात् द्वित्वं सिद्ध्यति। तेन संयुयन्ता इति रूपं सिद्ध्यति। यदि लोपः नित्यः स्यात् तर्हि अत्र द्वित्वे कृते लोपस्य प्रवृत्त्या द्वियकारक रूपस्यैव श्रवणं स्यात् न तु त्रियकारकस्य। एवं सति अत्र सानुनासिकस्य यकारस्य द्वित्व संपादनाय यर्प्रत्याहारान्तर्भावार्थं सानुनासिक यकारस्य अनुदित सूत्रे अंग्रहणोपादान प्रयास विफलः स्यात्। यद्यपि संयुयन्ता इत्यत्र हलोयमाम विलोप इति सूत्रेणैव लोप प्राप्तिः, तथापि ज्ञापकानां सामान्यापेक्षपक्षम् अवलम्ब्य झरोझरि सवर्णे इति सूत्रेपि अंग्रहणेन ज्ञापकेन विकल्पानुवृत्तिः साध्यते। उभयोरपि सूत्रयोः झयोः अन्यतरस्यामिति सूत्राद् अनन्तरं पठितत्वात्। एवं च अनुदित सूत्रस्थम् अङ्ग्रहणमेव अत्र विकल्पानुवृत्तौ प्रमाणं न तु शरोचि इति सूत्रमिति ज्ञातव्यम्।